नमस्ते। अपि सर्वं कुशलम्? सर्वे गृहपाठं कृतवन्तः वा? न भगिनी, गृहकार्यम् अधिकमासीत्। अहमपि न कृतवती भगिनी। कार्यालयस्य कार्यं बहु अधिकमासीत्। पुत्रस्य गृहपाठम् अधिकमासीत्, अतः मम गृहपाठं कर्तुं समयः न आसीत्। कार्यालयस्य निमित्तं सर्वदा प्रयाणं भवति। गृहपाठस्य कृते कुतः समयः? भगिनी, मम समयः पूजापारायणे गतः। किमर्थं गृहपाठं नहि रक्षति दुष्कृतिकरणे भज गोविन्दम् इति आदिशङ्कराचार्य बोधितवान् किल? मेरे भजगोविन्दम् इति गीतम् अवगन्तुं किञ्चित् व्याकरणज्ञानम् आवश्यकम्। तावत् पठनीयं खलु? भगिनी, गणेशोत्सवः आगच्छति किल? अतः काल अधिकम् आसीत्। गृहसज्जीकरणीयम्, गृहस्य अलङ्कारं करणीयं, पूजा करणीया। सर्वेषां कृते पाकं पचति। सर्वेषां कृते पाकं करणीयं, मोदकानि निर्मातव्यानि। चिन्तनं करोमि चेत् एव श्रान्तः भवामि। मिष्टान्नानि खादित्वा मम स्वास्थ्यं नष्टः भवति। मोदकप्रिया अहमपि लम्बोदर भविष्यामि इति मम भीतिः। मम पत्नी प्रतिवेशिनाम् अपेक्षया सर्वम् अधिकं करोति, अतः धनस्य व्ययम् अधिकमेव भवति। मम पत्नी तु सर्वेषु उत्सवसमयेषु नूतनवस्त्राणि क्रीणाति। उत्सवसमयः तु मम भीतिम् एव जनयति। एते उत्सवः किमर्थं भवति? कस्य वा लाभः? व्यापारिणां कृते एव लाभः, अस्माकं कृते महान् नष्टः। अहो, कथम् एतत् विपरीतचिन्तनम्? विपरीतं कथं भगिनि? यत् किमपि वयम् उक्तवन्तः तत्सर्वं सत्यमेव खलु। करणीयानि कार्याणि अधिकानि एव। सत्यम् अङ्गीकरोमि, कार्याणि अधिकानि भवन्ति इति। किन्तु एषः उत्सवस्य दोषः न। उत्सवस्य दोषः? तर्हि कस्य दोषः? अस्माकं दृष्ट्या एव दोषः। तत्कथं? वदामि। प्रथमम् एतस्य उत्तरं ददातु। वयम् उत्सवान् किमर्थम् आचरामः? अस्माकं परम्परा अस्ति। सत्यं। प्रति उत्सवस्य वैदिकं वा पौराणिकं वा ऐतिहासिकं वा मूलं भवति। गणेशः विघ्नविनाशकः भवति, अतः सः प्रथमपूज्यः इति शिवपुराणे शिवेन घोषितः। तस्मात् कारणात् एव भाद्रपदशुक्लचतुर्थ्यां वयं गणेशोत्सवम् आचरामः। भवतु नाम, किमर्थं प्रतिवर्षम् आचरणीयम्? अयि, अस्माकं पूर्वजाः आचरितवन्तः इति कारणात् वयं सर्वे जानीमः। यदि आलस्यात् वयं न आचरामः चेत् अस्माकं सन्ततयः भाविप्रजाः सर्वं विस्मरन्ति। विस्मरन्ति चेत् का हानि? विस्मरन्ति चेत् परम्परां संस्कृतिं च विस्मरन्ति चेत् ते धर्मं
अस्माकं विश्वासं दृढीकरोति, भगवती भक्तिं वर्धयति। तस्मात् किं भवति? जीवने यत्र कुत्रापि अधर्मकार्यं वयं पश्यामः चेत् वयं निराशं न प्राप्नुमः। भगवान् सर्वं सर्वदा पश्यति, सर्वं समीकरोति इति पुनस्मारणं भवति। प्रायः तस्मात् कारणात् एव भिन्नभिन्नसमयेषु भिन्नभिन्न उत्सवाः भवन्ति। आम्, नूतनवर्षात् आरभ्य श्रीरामनवमी, गणेशोत्सवः, श्रीकृष्णजन्माष्टमी, वरलक्ष्मीव्रतः, नवरात्रिव्रतः, दीपावली, मकरसङ्क्रान्ति इति सर्वदा कोऽपि उत्सवः भवति। आम्, ऋतुसङ्केतकं वा, सूर्यसङ्क्रमणं वा, कृषिसम्बन्धं वा उत्सवाः भवन्ति। तत् किमर्थम्? वदामि, मानसिकरीत्या पश्यतु। यदि प्रतिदिनम् उत्तिष्ठामि, कार्यं करोमि, खादामि, निद्रामि इति जीवनं भवति चेत् कियत् नीरसं भवति। आमां, बहु नीरसं भवति। उत्सवसमये एव नूतनस्य अपेक्षा, मित्रबान्धवैः सह मेलनं, भगवतः पूजनं, मिष्टान्नवितरणं, निर्जनेभ्यः दानम् इत्यादिभ्यः अस्माकं मनस्सु शान्तिं, तृप्तिम्, आनन्दं च अनुभवामः। किन्तु मित्रेभ्यः, बान्धवेभ्यः च शिरोवेदना एव प्राप्नोमि। अयि, सन्मित्रं सर्वदा साहाय्यं करोति, स्नेहेन मनो बध्नाति इति बन्धुः। तादृशैः जनैः सह आचरामः चेत् शिरोवेदना कथम्, आनन्दमेव। उत्सवाः सामाजिकरीत्या सौहार्दं, सख्यं च पोषयन्ति। ओहो, वितरणम् इति भगिनी उक्तवती। स्वयमेव मोदकानि ददाति चेत् निश्चयेन लम्बोदरः भवति। साधु साधु, वितरणं कृत्वा किञ्चिदेव तदेव उत्तमम्। अपि च सर्वदा उत्सवसमये नूतनवस्त्राणि धर्तव्यानि इति नियमः नास्ति। सत्यं, वृद्धेभ्यः भोजनं, वस्त्रं, विद्यादिकं दद्मः चेत् कोऽपि वरम्। सर्वं सम्यक्, किन्तु अधिकं कार्यं कर्तुं न इच्छामि। प्रतिदिनं किञ्चित् स्वच्छीकरणं कुर्मः चेत् उत्सवदिने अधिकः श्रमः न भवति। यथा प्रतिदिनं किञ्चित् गृहपाठं कुर्मः चेत् वर्गदिने अधिकं कार्यं न भवति किल। पश्यतु, शिक्षिकायाः चिन्तनं सर्वदा गृहपाठे। आं भोः, किन्तु प्रतिदिनं किञ्चित् स्वच्छीकरणं वा गृहपाठं वा कर्तुं शक्नोमि। साधु साधु, परन्तु धनव्ययः तु भवति। धनव्ययं न इच्छामि। मम पत्नी प्रतिवेशिनाम् अपेक्षया अधिकान् अलङ्कारान् करोति। तैः सह सर्वदा स्पर्धा। अतः मम कोशः शून्यः एव। विभवे यश्च सन्तुष्टः तस्य स्वर्गः इहैव च इति चाणक्यनीत्या वयं पठितवन्तः खलु। आं पठितवन्तः, परन्तु अर्थं विस्मृतवान्। चिन्ता मास्तु।
पुनः वदामि, यदि कोऽपि स्वस्य धनस्य विषये सन्तुष्टः भवति तर्हि अस्मिन् भूलोके एव सः स्वर्गः इव आनन्दम् अनुभवति। एतत् मम कस्मिन् वदामि? अरे, सर्वदा किमर्थं पत्न्या दोषान् आरोपयति? एतत्तु सर्वेषां कृते। अपि च अस्माकं पूर्वजाः सर्वे मिलित्वा एव अलङ्कारान् कुर्वन्ति स्म। आधुनिककाले सर्वदा स्पर्धा, सा वर्जनीया। भगिनी, सर्वत्र पृथक् पृथक् एव जीवामः। अस्मिन् काले कथं मिलित्वा आचरामः? उत्तमः प्रश्नः। वयम् अस्माकं संस्कृतवर्गे एव किमर्थं न आचरामः? वयं सर्वे संस्कृतस्य अनुरागिणः, अतः अस्माकं वर्गे एव संस्कृतिम् अनुसृत्य सर्वान् उत्सवान् आचरामः। विमवर्गे गणेशस्य स्तोत्राणि अर्थसहितं पठामः। उत्तमम्। वयं वर्गस्य समयस्य पूर्वम् आगत्य गणेशमूर्तयः अलङ्कारं करवामः। नूनम् अहमपि पूजाद्रव्याणि आनयिष्यामि। गणेशस्य अष्टोत्तरनामावलिं स्तुवन्तः अर्चनां करिष्यामि। सर्वे मिलित्वा मोदकानि, फलानि, पानकं च आनिष्यामः। साधु साधु, संस्कृतछात्रेण सह आचरामः चेत् आनन्दः द्विगुणः भवति। आम्, संस्कृतपठनेन सह न केवलं ज्ञानवर्धनं परन्तु मैत्रीभावः अपि वर्धते। आम्, संस्कृतिः अपि रक्षिता भवति। अतः संस्कृतवर्गः एव उत्सवानाम् उत्सवः। सम्यक् उक्तं भवता। ज्ञानदीपः, परम्परा पोषकः, शास्त्रविचारकः, संस्कृतवर्गः एव उत्सवानाम् उत्सवः। उत्सवानाम् उत्सवः। तादृशे संस्कृतवर्गे गणेशपूजा मह्यं बहु रोचते। उत्तमम्। एतस्यां गणेशपूजायां मम विशेषप्रार्थना अस्ति। विघ्नविनाशकः प्रार्थनां स्वीकृत्य अनुग्रहं कुर्यात्। प्रार्थना भगिनी। वदामि, सर्वे संस्कृतछात्राः गृहपाठं कुर्युः इत्येव। भवान् सम्यक् उक्तवान्। भगिनी सर्वदा गृहपाठस्य विषये एव चिन्तयति। किन्तु अस्माकं लाभाय एव खलु। भगिनी, भवत्याः प्रार्थना पूर्णा भवति। वयं सर्वे गृहपाठं कुर्मः। अधुना अहं सन्तुष्टा अस्मि। भवन्तः अपि अस्माकं संस्कृतवर्गम् आगच्छन्ति किम्? उत्सवाः भवन्ति, मोदकानि भवन्ति, फलानि भवन्ति, गृहपाठाः अपि भवन्ति। धन्यवादः।